अपवित्र पवित्रो वा सर्वावस्थांगतो हि वा यस्मरेत् पुण्डरीकाक्षं सवायाभ्यन्तरशुचिः सर्वं शुचिः। ओमानो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतासो द्विदः देवानो यथा सदमृधे रायुवो रक्षितारो देवानां भद्रासु मतिरिजूयतां देवानागुंरातिरभिनो निवर्ततां देवानागुं शक्यमुपसेति मा भयं देवान् प्रतिरन्तु जीवसेतान् पूर्वया निविदाहुमहे भगं मित्रमदितिं दक्षमश्रिदं हर्यमणं वरुणगुं सोममश्विना सरस्वती नः सुभगा तन्नो बातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतन् युवं तमीशानं जगतस्थस्तु सरस्वतीं धियं जिन्नमवसेहुमहे वयं मा पूखानो यथा वेदसामसद्वृधे रक्षिता स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः बृहस्पतिर्दधातु बृहदस्वा मरुतः पृष्टिमातरः सुभंज्या बाणो विदधे कुयग्मयः अग्निजुहा मनवः विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुभांसस्तनोभिर्वैतं यदायुः शतमिन्नु शरदो अन्ति देवा यत्रा नश्चक्राजरसन्तनूनां मा पुत्रासो यत्र पितरो भवन्ति मानो मध्यारि अदितिर्दौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवादितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगुं शान्तिरेव शान्ति सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो पशुभ्यः सुशान्तिर्भवतु श्रीमन्मागणाधिपतये नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवता वाणी हिरण्यगर्भाभ्यां नमः श्रीलक्ष्मी नारायणाभ्यां नमः श्री उमा महेश्वराभ्यां नमः सचिपुरंदराभ्यां माता पितृचरणकमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नसज्जा शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभिषितात् सिद्ध्यर्थं पूजितो यः सुराः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थ शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां येषां हृदयस्थो भगवान् मङ्गलायतनो हरि तदेव लग्नं सिद्धं तदेव ताराबलं चन्द्रबलं विद्याबलं दैवबलं तदेव लक्ष्मीस्पतेन्द्रेन्द्रक्षुभरामि लाभस्तेषां जयस्तेषां कुतस्तेषां परा येषाम् इन्दिवरस्यामो हृदयस्थो जनार्दन यत्र योगेश्वर कृष्णो यत्र पार्थो तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम सर्वेष्वारम्भकार्येषु त्रयस्त्रीभुवनेश्वरा देवादिशन्तु न सिद्धिं ब्रह्मेशान् विनायकं गुरुं भानुं ब्रह्म विष्णुमहेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकारात् सिद्धये सर्वकार अपसर्वन्तु ते भूता ये भूता विघ्नकर्तारस्ते नश्यन्तु शिवाज्ञापक्रामन्तु भूतानि पिशाचा सर्वतो दिशं सर्वेषां अवरोधेन पूजा कर्म यदत्र संस्थं भूतं स्थानमाश्रित्य सर्वतः स्थानं त्यक्त्वा तत्सर्वं यत्र भूतप्रेतपिशाचाद्यापक्रामन्तु राक्षसा स्थानादस्मद्भ्रन्तुन्य स्वीकरोमि भूतानि राक्षसा वापि यत्र तिष्ठन्ति केचन ते सर्वे गच्छन्तो पूजा कर्म एतैर्मन्त्रैः सर्वदिक्षु वामपादेन भूमिं त्रिवारम् उदकस्पर्श ततः वाम भागे पूजा
तत्त्वायामि ब्रह्मणा बन्धमान सदा शास्त्रे यजमानो हविर्विहेडमानो वरुणे हवोद्रशं समानाय मकरस्थं पाशस्थं अम्बसापतिमि आवाहे प्रतीचीशं वरुणं भूर्भुवस्वस्मिन् कलशे वरुणं साङ्गं सपरिवारं सायुधम् आवायां स्थापय प्रतिष्ठापनं मनोज्योतिजुषतामाज्यस्य बृहस्पतिर्यज्ञमिमं तनोत्वरिष्टं यज्ञगुं सहिमं ददा विश्वे देवास हिमादयन्तामो प्रतिष्ठा वरुणाय वरुण सुप्रतिष्ठो प्रतिष्ठाप्यों भूर्भुवस्व वरुणाय नमः सर्वोपचारार्थे गन्धार्पुष्पाणि इत्यादि पंचोपचारे संपूज्य तत्त्वायाम् अनेन पूजनेन वरुणप्रियतां तथा नामिका कलशं सृष्टाय मंत्रेत कलशस्य मुखे विष्णु कंठे रुद्र मूले तसोरमा मध्ये मातृगणा कुक्षौ तु सागरा सर्वे शतद्वीपा ऋग्वेद यजुर्वेद सामवेदो अथर्वणांगस्य सहिता सर्वे कलशामु गायत्री चात सावित्री शांति पुष्टिकरिथायान्तमो शान्तर्तं दुरितक्षय गंगे चैमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् सन्निधि ब्रह्माण्डोदर तीर्थानि करसृष्टानि तेरवे तेन सत्येन मे देवा तीर्थं देहि ततो पूजनं पूर्वे ऋग्वेदाय नमः दक्षिणे ऋग्वेदाय नमः पश्चिमे उत्तरे अतरुण कलशमध्ये अपांपते संपूज्य गायत्र्यादिभ्यं सकलदेवता पंचोपचारैरभ्यर्च कलशं देवदानव संवादे मध्यमाने महोदध उत्पन्नता कुंभोपद्रुतो तत्त्वे सर्वतीर्थानि देवा सर्वे त्वयि तिष्ठन्ति भूतानि त्वयि प्राणा प्रतिष्ठा शिव स्वयं तमेवासि विष्णुत्वं च प्रजापति आदित्यावसमो रुद्रा विश्वे देवा त्वयि तिष्ठन्ति सर्वे व्यतकाम तत्प्रसादादिमां पूजां कर्तुमे सान्निध्यं कुरु मे देव प्रसन्नो अंकुशमुद्रया सूर्यमण्डला सर्वान् तीर्थानि आवाह्य वमिति मूलेन अष्टवारम् अभिमन्त्र्य तस्मादुदकादुदकं गृहीत्वा पूजा द्रव्याणि ताम च पुनः सल्पोदकबाधाय स्वात्मानम् अपवित्रो वा सर्वावस्थां यस्मरेत् पुण्डरीकाक्षं सवाय आपोष्टामयो भुवस्थान ऊर्जे दधातन महेरणाय यो वा शिवतमो रसतस्य भाजयते अनौषधिरिव मातरा तस्मारंगमा यस्य क्षाय जनता आपोजन पश्चात् कलशकमुद्राम् अथ दीपपूजनम् अग्निर्ज्योतिर्ज्योतिरग्निस्वाहा सूर्यो ज्योतिज्योतिः सूर्यः अग्निवर्चो ज्योतिर्वचः स्वाहा सूर्यो वर्चो ज्योतिर्वचः ज्योति सूर्यः सूर्यो ज्योति स्वाहा भूर्भुवस्व दीपदेवताय आवायामि सर्वोपचारार्थे गन्धार्पुष्पाणि समर्पयामि नमस्करोमि भो दीपदेवरूपस्थं कर्मसाक्षी यावत् पूजा समाप्ति स्यात् तावदत्र अनेन पूजनेन दीपदेवता शंखपूजनं शंखे जलपूरणं शंखं चन्द्रात् वरुणं च पृष्ठे प्रजापति विद्यादग्रे गंगा त्रैलोक्ययान तीर्थानि वासुदेवस्याज्ञया शंखे तिष्ठति वीरेन्द्र तस्मात् शंखम् अग्निऋषिः पवमान पाञ्चजन्य उपयाम गृहीतो सग्नेत्वा एकदेयो निरग्नेत्वा भूर्भुवस्व शंकरदेवताय नमः आवायामि सर्वोपचारार्थे गन्धार्पुष्पाणि नमस्करोमि त्वं पुरा सागरोत्पन्नो विष्णावृत्ताकरै नमिता सर्वदेवश्च पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्खमुद्रां घण्टापूजनम् आगमार्थदेवानां गमनार्थ घण्टानादप्रगुर्वीतवस्तात् घण्टां सुपर्णोति गर्त्मा श्रीविते शिरोगायत्रंजक्षुभृद्रं तोमात्मा छन्दागुंसिंगान् यजुगुंसि सामते तनुर्वाम दिव्यं यज्ञायज्ञं पुष्पंजिष्ण्यास सुपर्णोति गर्त्मा दिवंगत सस्वपतौ भूर्भुवस्व घण्टस्थाय गरुडाय नमः आवायामि सर्वोपचारार्थे गन्धार्पुष्पाणि नमस्करोमि गरुडमुद्राम् ओम तत्सत् विष्णुर्विष्णुर्विष्णु श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य ब्रह्मणोऽन्नि द्वितीये परार्धे श्रीश्वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे भूर्लोके द्वीपे भारतवर्षे भरतखण्डे आर्यावर्तैक देशांतर्गत इंद्रप्रस्थनगर विश्वनाथ संन्यास आश्रमे विक्रमसके बौद्धावतारे
पिंगलनाम संवत्सरे श्रीसूर्ये दक्षिणाग्ने हेमंतरितो मासोत्तमे मासे कार्तिक मासे कृष्णपक्षे प्रतिपत्तिथौ भौमवासरे अनुराधा नक्षत्रे शोभन योगे ववकर्णे वृश्चिक राशिस्थे श्रीचंद्रे तुला राशिस्थे श्रीसूर्ये मेष राशिस्थे शिवगुरौ शेषेषु ग्रहेषु यथा यथा राशिस्थानस्तेषु सत्सु एवं ग्रह गुणगण विशेषेण विशिष्टायां स्वपुण्यतिथौ अद्य आत्मनः श्रुति स्मृति पुराणोक्त पुण्य फलप्राप्त्यर्थं कायिक वाचिक मानसिक सांसर्गिक चतुर्विध पातक द्रुतक्षयार्धम धर्म अर्थ काम मोक्ष चतुर्विध श्री परमेश्वर प्रीत्यर्थं च भगवतो श्रीकृष्ण परमात्मनः अत्र गोवर्धन धारणोत्सवे उत्सवनिमित्ते भगवतः श्रीकृष्णस्य पूजनं गणेशाम्बिकयोः पूजनपूर्वकम् अहं करिष्ये। रतो दूरमुदैति दैवं तदुषु तस्य तथैवैति दूरङ्गमं ज्योतिषं तन्मे मनः शिवशङ्कर हरि ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे बसो मम आहमजानि गर्भधमातमजासि अम्बे अम्बिके अम्बालिके न मानयति कश्चन स्वशस्तशुकः सुभद्रिकां काम्पील लम्बोदरं परमसुन्दरमेकदन्तं पीताम्बरं त्रिनयनं परमं पवित्रम् उद्यद्दिवाकरनिभोज्जलकान्तिकान्तं विघ्नेश्वरं या श्री स्वयं सुकृतनां भवनेश्वलक्ष्मी पापात्मनां कृतदयां हृदयेषु श्रद्धासतां कुलजनप्रभवस्य लज्जा तां त्वां नतास्मरि गणेशाम्बिकाभ्यां नमः। ध्यायामि आव ओम सहस्रशीरेखा पुरुषः सहस्राक्षः ऋतश्रुत्वा तिस्रांग आगच्छ देवदेवेश तेजो राशि त्वते क्रियमाणा मया पूजा गणेशाम्बिका आवाहनं समर्पयामि आसनं पुरुषये वेदगुं सर्वं जद्धूतं च भाव्यं रम्यं सुशोभनं दिव्यं सर्वसौख्यकरम् आसनं च मया दत्तं गृहाण परमेश्वर गणेशाम्बिकाभ्यां नमः। आसनं समर्पयामि पाद्यं ये तावानश्च महिमातो ज्यायांश्च पूरुषा पादोश्च नित्रिपादशाम् उष्टोदकं निर्मलं च सर्वसौगन्धसंयुतं पादप्रक्षालनार्थाय दत्तं ते गणेशाम्बिकाभ्यां नमः। पाद्यं समर्पयामि अर्घ्यं त्रिपादोर्धौतपुरुषा पादोस्येहा भवत् पुनः ततो विकङ्गक्रामशासनानसने अर्घ्यं गृहाण देवेश गन्धपुष्पा ताम्रपात्र फलतो गणेशाम्बिकाभ्यां नमः। समर्पयामि आचमनीयं ततो विराट जायत विराजो अधिपूरुषः स जातो मिमतो पुरा सर्वतीर्थसमायुक्तं सुगन्धिं निर्मलं जलम् आचम्यतां मया दत्तं गृह श्रीगणेशाम्बिकाभ्यां नमः। आचमनीयं समर्पयामि स्नानं तस्माद्यज्ञा सर्वहुता संभृतं प्रगदाज्यं पशुस्तां चक्रे वा ग्राम्या सजे गंगा सरस्वती रेवा पयस्नि स्नापितोऽसि मया देवत शान्तिम् ओम स्नानं समर्पयामि पयस्नानम् ओम पयः पृथिव्या पयो खदीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वती प्रदिशा सन्तु गणेशाम्बिकाभ्यां नमः। पयस्नानं पयस्नानान्ते शुद्धो ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशुपतये कर्णायामावलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः। शुद्धोदक स्नानान्ते आचमनीयं जलं समर्पयामि तद ओम दधिक्रामणो अकारिशं ज्येष्ठो रसस्वाजिनः सुरभिनो मुखा प्रण आयुपुंसिता गणेशाम्बिकाभ्यां नमः। दधिस्नानान्ते शुद्धो ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेताक्षो रुणस्ते रुद्राय पशुपतये कर्णायामावलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः। शुद्धोदक स्नानान्ते आचमनीयं जलं
घृतस्नानम् ॐ घृतं मीक्षे घृतं वस्यो निघृते श्रुतो घृतं अनुसदमापमादय स स्वाहा कृतं वृषभ गणेशाम्बिकाभ्यां नमः घृतस्नानं घृतस्नानान्ते शुद्धो ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः रुद्राय पशुपतये करणायां नभो रूपाः पार्जन्याः गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं सब ततः मधुस्नानौ मधुबातारितायते मधुक्षरन्ति सिन्धवः माधीर्णा सन्तोषधि मधुनक्तमुतो मधुमत्पार्थिवकुङ्ग्रजः मधुद्यौरस्तुना मधुमानो वनस्पति मधुमा माद्दीर्घाभो गणेशाम्बिकाभ्यां नमः मधुस्नानं मधुस्नानान्ते शुद्धो ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय कर्णायाम् अवलिप्ता रौद्रा नवो रूपाः गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं शर्करास्नानम् ॐ अपाक सूर्ये सन्तगुं समाहितम् अपाग्नसयोर्स त्वां जुष्टं गृह्णामि शते यो निरिन्द्राय त्वां गणेशाम्बिकाभ्यां नमः शर्करास्नानं शर्करास्नानान्ते शुद्धो शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशुपतये कर्णायाम् अवलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं स पञ्चामृतस्नानवो पञ्चनद्यः सरस्वतीमपि यन्ति शस्त्रोतसः सरस्वती तु पंचधासो देशे गणेशाम्बिकाभ्यां नमः पंचामृतस्नानं पंचामृतस्नानान्ते शुद्धो ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुद्राय पशुपतये कर्णायाम् नवो रूपाः पार्जन्याः गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ततः ॐ त्वां गन्धर्वा अखनस्त्वामिन्द्रस्त्वां प्रियस्पतिस्त्वां मोखदे सोमो राजा विद्वान् विस्मादम् गणेशाम्बिकाभ्यां नमः गन्धोदकस्नानं गन्धोदकस्नानान्ते शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय कर्णायाम् अवलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ततः सुगन्धतैलानुलेपनं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविभवन्दनामृतोर्मुक्ति गणेशाम्बिकाभ्यां नमः सुगन्धितैलस्नानं समर्पयामि सुगन्धितैल शुद्धोदकस्नानं ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशुपतये कर्णायाम् अवलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं उद्वर्तनस्नानं ॐ अगुंसुनाथे अगुंसुः प्रजतां परुखा परो गन्धस्ते सोममोतु मदाय उद्वर्तन गणेशाम्बिकाभ्यां नमः उद्वर्तनस्नानं उद्वर्तनस्नानान्ते शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशु कर्णायाम् अवलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि तथा गन्धं गन्धद्वारां पुरादरसां नित्यपुष्टां ईश्वरीं सर्वभूतानां तामेव श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठचन्दनम् ॐ अक्षन्नमी मदन्तयव प्रियादुषतः यो जानिन्द्रते हरि अक्षता सुरश्रेष्ठ कुङ्कुमाक्ता मया निवेदिता भक्त्या गृहाण श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्याप्तम् इष्टनिखाण सर्वलोकं नमो बिल्विने च कवचिने च नमो वर्मिणे च वरुथिने च नमाश्रुताय च दुन्दुभ्याय च हनन्याय च काण्डात् काण्डात् प्ररोहन्ति परुष एवानो दूर्वे प्रतनो स
सहस्रेण शतेन इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्पाग सुरेश महालक्ष्म्यै नमः। तुलसीदलानि समर्पयामि उत्तरे निर्माल्यं पुनः गन्धापुष्पैः सम्पूज्य यथाभिषेकम्। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं त्वमेव केवलं हर्तासि तमेव सर्वं खलु इदं ब्रह्मासि तं साक्षात् ऋतं वच्मि सत्यं वच्मि अवतमाम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात् अवपुरस्तात् अवोत्तरात्ताद् अवदक्षिणात् अवचोर्धात्ताद् अवाधरात् सर्वतो मां पाहि पाहि समन्तास्तं वाङ्मयस्तं चिन्मयस्तं आनन्दमयतं ब्रह्ममयतं सच्चिदानन्दादिति तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमय विज्ञान सर्वं जगदिदं दत्तो जायते सर्वं जगदिदं दत्तस्तिष्ठति सर्वं त्वयि लयमेष्यति सर्वं त्वयि प्रत्येति त्वं भूमिरापो अनलो नीलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तं अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारः त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुं तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं ब्रह्मपूर्वस्वरो गणादीन पूर्वमुच्चार्य पर्णादीन अनुस्वार परतर अर्धेन्द्र रचितं तारेण रुद्धम एतत्तमनुस्वरूपं गकार पूर्वरूपं नाद संधानं संगीता संदेशै सा गणेश विद्या गणकर्षि निश्चित गायत्री गणपतिर्देवता ओं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं वरदं च वरदं हस्तैर्बिभ्राणं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैः भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्टादो प्रकृते एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नस्यां चन्द्रां जातवेदो मावह ताम् आवह जातवेदो लक्ष्मीं यस्यां हिरण्यं विन्देयं कामस्वम् अश्वपूर्वमृतमध्यमस्तिनाथ श्रियं देवपवे श्रीर्मां कांसोस्मितां हिरण्यप्राकारम् आरुद्रं जलतिं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यो चन्द्रां प्रभासां यशसा श्रियं लोके देवजुष्टामुदारां तां पद्मिनी शरणम् अलक्ष्मीर्मेन सतां तां वृणयात् तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वा तस्य फलानि उपैतु मां देवसखः कीर्तिश्चमणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कृत्यं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं अभूतिमसमृद्धिं च सर्वान् ऋत्वे गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्यणीमीश्वरीं सर्वभूतानां तामेव मनसः काममाकूतिं वाच सत्यमसि मयि पशूनां रूपमन्यस्य मयि श्रीश्रयतामेषा कर्दमेन प्रजाभूता मयि सम्भव श्रियं वासय मे कुले मातरं पद्ममालिनीमापसृजन्तुष्णिग्धानि चिक्लित नीचदेवी मातरं श्रियं वासय मे कुले आरद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां ऋणुलक्ष्मीं जातवेदो आरद्रां य कर्णीं अष्टिं सुवर्णां हेममालिनीं सूर्यां जातवेदो मावह तामावह जातवेदो लक्ष्मीं यस्यां हिरण्यं प्रभूतं गावो दास्वस्वान् विद्येन पुरुषा य शुचि प्रयतो भूत्वा जुहुयात् सुक्तं पंचदशं च श्रीकामः सततं जपे श्रीकामः ओम सर्वे वै देवादेवतस्तु काशित्तं महादेवीति सा वृदं ब्रह्मस्वरूपिणी मत्ता प्रकृतिपुरुषात्मकं शून्यं च अहम् आनन्दानान् अहं विज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पंचभूतानि अहम् अखिलं जगद्वेदोऽहम् अवेदोऽहं विद्याहम् अविद्याहम् अजाहम् अनजाहम् अधश्चोदं ज्योतिर्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहम् आदित्ये वरुणा भुवो विभार्म्यहम् इन्द्राग्न्यहम् अश्विना बुभो अहं सोमं त्वष्टारं पूषणं भगं दधा अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मते सुप्राभ्ये यजमानाय
अहम राष्ट्रीय संगमनी वसूनां चिकीदृषि प्रथमा यज्ञानाम् अहम शुभे पितरमस्य मूर्धन मम योनिरवसन्त य एवं वेद सदैव सौदवाप्नोति ते देवा नमो देव्यै महादेव्यै शिवाय सत्तं नमः नमः प्रकृते भद्राय नियता ताम अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलजुष्टां दुर्गां देवीं शरणं प्रपद्यामि असुरान्नाश्रित्रे ते नमः देवीं वाच तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रे समूर्जं दुहानाधे नुर्भागस्मान् कालरात्रिं ब्रह्मसुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षद्वितरं नमाम पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी अदितिर्यजनिष्ठदक्षया दुहिता तव तां देवानुजायन्तः भद्रा व्रतबन्धवा कामो योनि कमला वज्रपाणि गुहासा पुनर्गुहा सकला माया च पुरुषैषा विश्वमातादिविद्योमयी सा शक्ति सा विश्वमोहिनी पाशां धनुर्बान्धरा एषा श्रीमहाविद्या य एवं वेद नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वथा सैषाष्टौ वसवः सैषैकादशरुद्राः सैषा द्वादशादित्या असोपाश्च सैषा यातु धानासुरा रक्षांच पिशाचा यक्षा सिद्धाः सैषा सत्तरस्तमांसि सैषा ब्रह्मसुर सैषा प्रजापतीन्द्रमनव सैषा ग्रह नक्षत्र ज्योतिषी कला काष्ठादिकालरूपिणीं तामहं प्रणोमि नित्यं पापापहारिणीं देवीं मुक्तिमुक्ति अनन्तां विजयां शुद्धां शरण्यां शुभदां शिवां बीयधिकार संयुक्तं बीतिहोत्र अर्धेन्द्रहितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यस्य शुद्धचेतसा ध्यायन्ति परमानन्दमया ज्ञानां वाङ्माया षष्ठं भक्तिसमन्वितं सूर्यो वाम श्रोत्रबिन्दु संयुक्तारुतीयक नारायणेन सम्मिश्रो वायुश्च विच्चेन वारणको न स्यात् महदानन्ददायक हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्गधरां सौम्यां वरदा त्रिनेत्रां रक्तवसनां भक्तकां दुःखां भजे नमामृतां महादेवी महाभयविनाशिनी महादुर्गा प्रसवनीं महाकार यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मात् यज्ञेयास्यान्तो न लभ्यते तस्मात् स्या लक्ष्यं नोपलक्ष्यते तस्मात् अलक्ष्यास्या जननं नोपलभ्यते तस्मात् सर्वत्र वर्तते तस्मात् एका एकैव विश्वरूपिणी तस्मात् तेनैका तैव उच्यते यज्ञेयानन्ता लक्षा जानैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या सैषा दुर्गा प्रकृता तां दुर्गां दुर्गमां देवीं दुराचार विघातिं नमामि भावभीतोऽहं संसारात् इदम् अथर्वशीर्षं यो अधीते स पञ्चथर्वशीर्षं प्लावनोति इदम् अथर्वशीर्षम् अज्ञात्वायुर्चां स्थापयति शतलक्षं स्वार्चा सिद्धिं विन्दति शतमष्टोत्तरं चास्य पुरश्चर्या दशवारं पठेद्यस्तु सद्य पापै प्रवृत्ते महादुर्गाणि तरति महादेव्या प्रसादता सायमदीयानो दिवसकृतं पापं प्रातरदीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति निशीथे तुरीयसन्ध्यां जप्त्वा भाक्ष नूतनायां प्रतिमां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठां जप्त्वा प्राणानां बहुमा शून्यां महादेवी सन्निधौ जप्त्वा महामृतं तरति स महामृतं तरति ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशुपतये कर्णा अवलिप्ता रौद्रा नभो रूपाः महालक्ष्म्यै नमः अभिषेक स्नानान्ते शुद्धोदक स्नानम् ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशुपतये कर अवलिप्ता रौद्रा नभो रूपाः पार्जन्या ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्तिः गणेशाम्बिकाभ्यां नमः सुगन्धितैलानुलेपनं समर्पयामि ततः वस्त्रम् ओम युवा सुवासा परिवीता सौश्रेयान् भवति जायमानः तं धीरासक्वय गणेशाम्बिकाभ्यां नमः वस्त्रान्ते आचमनीयं जलं सवर उपवस्त्रम् ओम युवा ज्योतिषा सा अग्ने विश्वरूपं संभयस्व विभाव गणेशाम्बिकाभ्यां नमः वस्त्रं समर्पयामि उपवस्त्रान्ते आचमनीयं जलं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत् सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुच्य शुभ्रं यज्ञोपवीतं समर्पयामि श्रीमन्मागणाधिपतये पवितान्ते आचमनीयं जलं समर्पयामि गन्धम् ओं गन्धद्वारां दुराधर्षां नित्यपुष्टि
पुष्टां ईश्वरीं सर्वभूतानां तां श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं विलेपनं सुरश्रेष्ठचन्दनम् ॐ अक्षन्नमीमदन्तयव प्रियादुशतास्तो शतसभानुवो यो जानिन्द्रते हरि अक्षतां सुरश्रेष्ठ कुङ्कुमात् मया निवेदिता भक्त्याग्र्याणपरं श्रीश्च ते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमस्य नो व्याप्तं इष्टन्निखाण वो मयि सर्वलोकं विवाहुञ्जाया हेतिं परिपादमान हस्तग्नो विश्वाभयुनान् विद्वान् पुमान् पुमाङ्कुशं परिपात नाना परिमलद्रव्याणि समर्पयामि गणेशाम्बिकाभ्यां परिमलद्रव्यान्ते पुष्पाणि यत्पुरुखं व्यदधूकतिधाव्यकल्पयन्ना मुखं किमस्यासीत् किं बाहु किं उरुपादा माल्यादीनि सुगन्धीनि मालित्यादीनि मया नृतानि पुष्पाणि पूजार्थं पुष्पाणि पुष्पमालां समर्पयामि पुष्पमालान्ते गणेशाय ओम नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूथिने च नमः श्रुताय च दुन्दुभ्याय च अनन्याय च काण्डात् प्ररोहन्ति परुखा परुषस्वरी ये बाणो दूर्वे सहस्रेण शते दुर्वाङ्कुराणो काण्डात् प्ररोहन्ति परुखा परुषस्वरी ये बाणो दूर्वे प्रतनो सहस्रेण श्रीमन्मा गणाधिपाय नमः उमापुत्राय नमः गणासनाय नमः ईशपुत्राय नमः सरस्वतीप्रदाय एकदन्ताय नमः इभवक्त्राय नमः मूषकवाहन कुमारगुरवे नमः रिद्धि श्रीगजाननाय नमः दुर्वाङ्कुरान्ते ओ इदं विष्णुर्चक्रमे त्रेधा निदधे पदं समूढमस्य पाग्सुदेश तुलसीदलं समर्पयामि महालक्ष्म्यै नमः तुलसीदलान्ते धूपं वो धूरसि दुर्वदुर्वन्तं दुर्वतं योऽस्मान् दुर्वतिदं दुर्वयं वयं दुर्वाम देवानागुं वनस्पति रसोद्भूतो गंधाढ्यो गंधोत्तम आग्रे सर्वदेवानां धूपोऽयं धूपम् आग्रापयं प्रत्यक्ष दीपं चंद्रमा मनसो जात चक्षोः सूर्यो जायत श्रोत्राद्वाश्च प्रांश्च मुखादग्नि प्रत्यक्ष दीपं दर्शयामि हस्तौ नैवेद्यं पुरतः संस्थाप्य ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी आचमनीयम् ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय समानाय स्वाहा पंचप्राणेभ्यः ततो धेन मुद्रां प्रदर्शय नाभ्याः आसीदन्तरिक्षगुं श्रेष्ठोर्द्यौः पद्भ्यां भूमृशास्त्रोत्रात् तथा लोकां धेनुमुद्रया प्रतिकृत्य ग्रासमुद्रया संतर्प्य तालित्रयं पुनराचमनीयं त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिदनस्तोर्मुख्ये मध्ये मध्ये पानिमुत्तरापोषणक्षप्रक्षालनं मुखप्रक्षालनं करोद्वर्तनार्थे चन्दनम् अगुंसुनाथे अगुंसु प्रचितां परुखा परुगन्धस्ते सोमोतु मदाय रसो करोद्वर्तनार्थे चन्दनं ऋतुफलं याः फलिनिर्या फला पुष्पायास्तपुष्पिणी बृहस्पति प्रसूतास्तान्नो मुञ्च इदं फलं मया देव स्थापितं तेन मे सफलावाप्तिर्भवि जन्मनि ऋतुफलानि समर्पयामि गणेशाम्बिका ऋतुफलान्ते ओम यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं कृष्णैद्म शरदभिः गणेशाम्बिकाभ्यां नमः हिरण्यद्रव्यदक्षिण हिरण्यगर्भ समवर्तताग्रे भूतस्य जातः पतिरेकासीत् सदाधार पृथ्वीन्द्यामुते मां कस्मै देवाय हिरण्यगर्भदक्षिणां समर्पयामि गणेशाम्बिकाभ्यां हिरण्यद्रव्यदक्षिणां दक्षिणान्ते एकतन्त्रेण नीराजनं च करिष्ये। ओम वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलादरुष्टात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं श्रीकृष्णपरमात्मने नमः ध्यायामि। ओमिदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्पाग्सुरे स्वाहा। ओ आवाहनं समर्पयामि सहस्रशीरेखा पुरुषः सहस्रपात सभूमिगुं सर्वतश्रुतात् आगच्छ देवदेवेश तेजोराशे जगत्पते क्रियमाणा मया पूजां गृहाण
श्रीकृष्ण परमात्मने नमः। आवाहनं समर्पयामि आसनं पुरुषये वेदगुं सर्वं यद्भूतं च भाव्यं यदन्येनातिरो रम्यं सुशोभनं दिव्यं सर्वसौख्य आसनं च मया दत्तं गृहाण परमेश्वर। श्रीकृष्ण परमात्मने नमः। आसनं समर्पयामि पाद्यं ये तावानश्च महिमातो जायांश्च पादस्य विश्वाभूतानि त्रिपादस्य उष्टोदकं निर्मलं च सर्वसौगन्धसंयुतं पादप्रक्षालनार्थाय दत्तं ते श्रीकृष्ण परमात्मने नमः। पाद्यं समर्पयामि अर्घ्यं त्रिपादोर्धौदैत्पुरुषा पादोस्येहा भवत् ततोऽपि कंव्यक्राम शासनानसने अर्घ्यं गृहाण देवेश गन्धपुष्पा ताम्रपात्र फलतो श्रीकृष्ण परमात्मने नमः। अर्घ्यं समर्पयामि आचमनीयं ततो विराट जायत विराजो अधिपूरुषा स जातो अत्यर्चितवसा भूमि सर्वतीर्थसमायुक्तं सुगन्धिं निर्मलं जलम् आचम्यतामहे दत्तं गृहीत्वा श्रीकृष्ण परमात्मने नमः। आचमनीयं समर्पयामि स्नानं तस्माद्यज्ञा सर्वभूता संवृतं पृषदात् पशुस्तां चक्रे वायव्यां नारण्य ग्राम्या गंगा सरस्वती रेवा पयस्नी नर्मदा जले स्नापितोऽसि मया देव शांतिं कुरु। परमात्मने नमः। स्नानं समर्पयामि पयस्नानम् ओं पयः पृथिव्यां पयो खदि खुपयो दिव्यन्तरिक्षे पयसतिः प्रतिशः सन्तु मयि। श्रीकृष्ण परमात्मने नमः। पयस्नानं समर्पयामि पयस्नानान्ते शुद्धबालः सर्वशुद्धबालो मणिबालशासिनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय कर्णायामवलिप्ता रौद्रा नभोरूपाः। श्रीकृष्ण परमात्मने नमः। शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि दधिस्नानम् ओं दधिक्राम्णो अकारिशं ज्येष्ठो सुरभिनो मुखाकरत प्रणायुपुंसिता। श्रीकृष्ण परमात्मने नमः। दधिस्नानान्ते शुद्धो ओं शुद्धबालः सर्वशुद्धबालो मणिबालशासिनः श्वेतः रुणस्ते रुद्राय पशुपतये कवलिप्ता रौद्रा नभोरूपाः पार्जन्। श्रीकृष्ण परमात्मने नमः। शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि घृतस्नानं ओं घृतं मिमिक्षे घृतं वशयो निघृते श्रुतो घृतं अनुस्वधमापमादय स्वसाः कृतं वृषभ। श्रीकृष्ण परमात्मने नमः। घृतस्नानान्ते शुद्धो ओं शुद्धबालः सर्वशुद्ध मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशुपतये कर्णाय अवलिप्ता रौद्रा नभोरूपाः पार्जन्। श्रीकृष्ण परमात्मने नमः। स्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ओं मधुस्नानं मधुवातारितायते मधुक्षरन्ति सिन्धवः माधीर्णा सन्तो मधुनक्तमुतोषसो मधुमत्पार्थिवपुङ्ग्र मधुदेवरस्तुना पिता मधुमानो मधुमा अस्तु सूर्यः माधीर्गावो। श्रीकृष्ण परमात्मने मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धोदकस्नानं शुद्धबालः सर्वशुद्धबालो मणिबाल आश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशुपतये कर्णाय अवलिप्ता रौद्रा नभोरूपाः पार्जन्। श्रीकृष्ण परमात्मने नमः। शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि शर्करा स्नानम् ओं अपाग्मुरसमुद्धय सगुं सूर्ये सन्त समाहितम् अपाग्मुरसस्यो ऋतोषिन्द्राय त्वां दृष्टं यो निरिन्द्राय त्वां दृष्टं। श्रीकृष्ण परमात्मने नमः। शर्करा स्नानान्ते शुद्धबालः सर्वशुद्धबालो मणिबालशासिनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशुपतये कर्णाय अवलिप्ता रौद्रा नभोरूपाः। श्रीकृष्ण परमात्मने नमः। शुद्धोदकस्नानान्ते पंचामृतस्नानं ओं पंचनद्यः सरस्वतीमपि यन्ति शस्त्रोतसः सरस्वती तु पंचधासो देशे। परमात्मने नमः। पंचामृतस्नानं पंचामृतस्नानान्ते शुद्धो ओं शुद्धबालः सर्वशुद्धबालो मणिबालशासिनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय कर्णायाम अवलिप्ता रौद्रा नभोरूपाः। श्रीकृष्ण परमात्मने नमः। शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि तथा गन्धोदक ओं त्वां गन्धर्वाकनस्त्वामिन्द्रस्त्वां प्रिय
बृहस्पतिस्त्वामोखदे सोमो राजा विद्वान् दक्षिणात् श्री कृष्ण परमात्मने नमः। गन्धोदकस्नानं समर्पयामि गन्धोदकस्नानान्ते शुद्धो ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो ऋणस्ते रुद्राय पशुपतये कर्णा अवलिप्ता रौद्रा नभो रूपाः पार्जन्या श्रीकृष्ण परमात्मने नमः। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि सुगन्धितैः ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षी श्री कृष्ण परमात्मने नमः सुगन्धितैलस्नान समर्पयामि सुगन्धितैलस्नानान्ते शुद्धोदकस्नानं ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो ऋणस्ते रुद्राय पशुपतये कर्णायामावलिप्ता रौद्रा नभो रूपाः श्रीकृष्ण परमात्मने नमः। शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ओम अगुंसुनाते अगुंसुः पृच्छतां परुखा परो गन्धस्ते सोममोऽवतु मदाय रसो कृष्ण परमात्मने नमः उद्वर्तन स्नानं समर्पयामि उद्वर्तन स्नानान्ते शुद्धो ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो पशुपतये कर्णायाम् अवलिप्ता रौद्रा नवो रूपाः पार्थ श्रीकृष्ण परमात्मने नमः। शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि तथा गन्धं गन्धद्वारां दुरादर्शां नित्यपुष्टां ईश्वरीं सर्वभूतानां तामियो श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठचन्दनम् ॐ अक्षन्नमीमदन्तयव प्रिया धूषतस्तोषतसभानवो प्राणविष्टयामति यो जानिन्द्रते अक्षतान् सुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिता मया निवेदिता वक्त्या ॐ व्रीहयश्चमे यवाश्चमे मासाश्चमे तिलाश्चमे मुदगाश्चमे कल्वाश्चमे प्रियङ्गवश्चमे नवश्चमे श्यामाकाश्चमे नीवाराश्चमे गोधूमाश्चमे मसूराश्चमे यज्ञेन कल्प ॐ श्रीश्चते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्याप्तम् इष्टन्निका ॐ मयि खाण सर्वलोकम् ॐ नम स्वीदं विष्णुर्विचक्रमे त्रेधानि ददे पदं समूढमसभागं सुरेश उत्तरे निर्माल्यं विसृज्य पुनः गन्धार्कपुष्पैः सम्पूज्य यथाभिषेकम्। ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुंसरतसृताततिशतसाङ्ग पुरुष ये वेदगुं सर्वं यद्भूतं यच्च भाव्यं मा उतामृतशेषानो जदन्येनातिरो एतावानस्य महिमातो यायांश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादश त्रिपादोर्धौदैत्पुरुषा पादोस्येहा भवत् पुनः ततो विकङ्कक्रामशासनानसने ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिततपसा भूमिमतो पुरा तस्माद्दिग्गा सर्वहुतः संवृतं पशुस्तां चक्रे वायव्यां नारण्या ग्राम्या सजे तस्माद्दिग्गा सर्वहुतरिचः सामान्य छन्दा तस्मादजु तस्मादजायत तस्मादस्वाजायन्त ये केचो भयादतः गावोज तस्मात् जाता अजावय तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवायजन् गृहय सजे यत्पुरुषं व्यदधो कतिधाव्यकल्पयन् मुखं किमस्यासत् किं बाहु किमुरुपादा उच्येते ब्राह्मणो समुखमासीद्वा कृतः उरुतशद्वैशा पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्राद्वाश्च प्राणसमुखादग्निरजायत नाभ्यासीदन्तरिक्ष जिष्णोर्दौः समवर्तता पद्भ्यां भूमदिशा श्रोत्रा तथा लोकां यत्पुरुषेण अभिखा देवा यज्ञमतन्वतबसन्तो स्यासीदाज्यं गृह्मेद्मः शरदभिः सप्ताश्वासन् परिदय श्रीशतसमिधा कृताः देवा जदन् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नतेह नाकं महिमान सतन्त्र पूर्वे साध्व्याः सन्धृति अद्यः संवृतः प्रतिवेदसात्स विश्वकर्मणः समवर्तताग्रे तशतुष्टा विदधु तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वात् प्रतिमेति नान्यपन्था विद्यते प्रजापति शरदि गर्भे अन्तर्जायमानो बहुधा विजायते तस्य
योनिं परिपश्यन्ति धीरा तस्मिन्नस्ततो गुणान् जो देवेभ्यः तपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवाग्रे यस्तैवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूप व्याप्तं इष्टं निखाणमयि खाण सर्वलोक सहस्रशीरेखा पुरुषा सहस्राक्षः सहस्रपातः भूमिगुं सर्वतसुता ततिस्वान् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं मा उतामृतशेषानो जदण्डेनातिरो एतावान् स महिमातो यायांश्च पुरुषा पादोस्य विश्वाभूतानि त्रिपादस्यामृतं त्रिपादोर्धौदैत्पुरुषा पादोस्येहा भवत् पुनः ततो विकङ्गक्रामशासनानशने ततो विराट जायत विराजो अधिपूरुषा स जातो अत्यरिच्य तपसा भूमिमथो पुरा तस्माद्यज्ञा सर्वहुता समृतं प्रगदाज्यं मा पशुस्तां चक्रे नारण्या ग्राम्या सृजे तस्माद्यज्ञा सर्वहुतरिचः सामान् छन्दा तस्मादजु तस्माद्जायत तस्माद् स्वाह जायन्त जे केचो भयादत्त गावो जग्रे तस्मात् जाता जावय तं यज्ञं वरिक प्रोक्षन् पुरुषं जात तेन देवाय जन्त साध्यारिखय सजे पुरुषं वेदधु कतिधा विकल्पयन्ना मुखं किमस्यासत् किं बाहु कि ब्राह्मणो सम्मुखमा कृतः उरुतशद्वैष पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्राद्वारिश्च प्राणसमुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं समवर्तत पद्भ्यां भूमिदिशा श्रोत्रात् तथा लोकां यत्पुरुषेण अभिखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं गृह्मैद्म शरदभिः श्वासन् परिधय श्रीशतसमिधा कृताः देवा जदनन्तन्वा पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्ना तेह नाकमहिमानः सदं तत्र पूर्वे सन्त्रिदेवाद्य संवृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तशतष्टाविदरूपैतन्मर्तस्य देवतमाजानमग्रे भेदामे महान्तमादित्यवर्णं तमसा परस्तात् तमेव दत्तात् पृथिवेति नान्यः पन्था विद्यते प्रजापतिस्तरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन्नस्ततो गुणानि विश्वा जो देवेभ्यः तपति जो देवानां पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवाग्रे यस्तैवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां होरात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्याप्तं इष्टं भौमयि खाण सर्वलोकम् ओम सहस्रशीरेखा पुरुषा सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतसुतातिस्राङ्गुलं मा पुरुष सर्वं यद्भूतं यच्च भाव्यं मा उतामृतशेषानो जदण्डेनातिरो एतावान् स महिमातो यायांश्च पुरुषा पादोस्य विश्वाभूतानि त्रिपादश्च त्रिपादोर्धौदैत्पुरुषा पादोस्येहा भवत् पुनः ततो विखङ्ग्यक्रामशासनानशने अभि ततो विराट जायत विराजो अधिपूरुषः तस्माद्यज्ञा सर्वभूतः संवृतं बृहदाज्यं पशुस्तां चक्रे वायव्यां नारण्या ग्राम्यां सजे तस्माद्यज्ञा सर्वभूतरिचः सामान् छन्दा तस्मादजु तस्माद्जायत तस्माद् स्वा जायन्त जे केचो भयादत्त गावो जग्रे तस्मात् जाता तं यज्ञं वरिक प्रोक्षन् पुरुषं जातमग्रत तेन देवाय जन्त साध्यारिखय सजे यत्पुरुषं वेदधु कतिधा विकल्पयन्न मुखं किमस्यासत् किं ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतवरूथसद्वेष पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जात चक्षोः सूर्यो श्रोत्राद्वायुश्च प्राणसमुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्टोर्द्यौः समवर्तता पद्भ्यां भूमिदिशा श्रोत्रात् तथा लोकां यत्पुरुषेण अभिखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं गृह्मैद्म शरदभिः श्रुताश्वासन् परिधय श्रीशतसमिधा यदनन्तन्वानाम् अपदनं पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्ना तेह नाकं महिमानः साध्व्याः सन्त्रिदेवाः अद्यः संवृतः प्रतिवेदशास्त्र विश्वकर्मणः संवर्तताग्रे तशतष्टाविदतु तन्वर्तस्य देवत
तमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसा परस्तात् तमेव विदित्वात् पृथिवेति नान्यः पन्था विद्यते प्रजापतिशर्ति गर्भे अन्तर्जायमानो बहुधा तस्य योनिं परिपश्यन्ति धीरा तस्मिन्नस्तत्र भुवनानि विश्वा जो देवेभ्यः तपति जो देवानां पुरोहिता पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो यस्तैवं ब्राह्मणो विद्यात् स देवा सन्वसे श्रीश्चते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्याप्तं ईष्टन्निखाणा वो मयिकाण हरि ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपातः स भूमिकुं शरदश्रुतात् पुरुष एवेदकुं सर्वं यद्भूतं यच्च भाव्यं उतां शेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्यायांश पादोस्य विश्वाभूतानि त्रिपादशां त्रिपादोर्धौदित्पुरुषा पादोस्येहा भवत् पुनः ततो विखं व्यक्राम शासनानशने अभि ततो विराट जायत विराजो अधिपुरुषः भूमिमथो पुरा तस्माद्यज्ञा सर्वभूता संवृतं बृहदाज्यं पशुस्तां चक्रे वायव्यानारण्याग्राम तस्माद्यज्ञा सर्वभूतरिचः सामान् छन्दा तस्माद् जायत तस्माद् स्वा जायन्त ये केचो भयादत्ता गावोः चक्रे तस्मात् जाता जावया तं यज्ञं वरिक प्रोक्षन् पुरुषं जातमकृता तेन देवा ऋषय सजे यत्पुरुषं व्यदधु कतिधाव्यकल्प मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्यते मुखमासीत् बाहुराजन्यः कृतौरुतसर्वेशः पद्भ्यां शूद्रो अजाय चन्द्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोत्राद्वाभ्या आसीदन्तरिक्षगुंशिष्टोर्द्यौः समवर्तता पद्भ्यां भूमिदिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण अभिखा देवा यज्ञमतन्वता गृह्मैत्मशरदभिः सप्ताशासन् परिदय श्रीशतसमिधा कृताः देवाजनन्तन्वानामवदनं पुरुषं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि कृतमान्यासन्न ते अनाकमहिमाना स्वतन्त्र पूर्वे साध्याः अद्यः संवृतः पृथिव्यैरसाच विश्वकर्मणः समवर्तताग्रे तशदृष्टा तन्मतश देव त्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वात् पृथिवेति नान्यः पन्था विद्यते प्रजापतिश्चरति अन्तर्जायमानो तस्य योनिं परिपश्यन्ति धीरा तस्मिन्नस्तद्रोणानि विश्वा जो देवेभ्यः तपति जो देवानां पुरोहिता पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवाग्रे यस्तैवं ब्राह्मणो विद्यात् स देवा सन्वसे श्रीश्चते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूप व्याप्तं इष्टन्निखाण वो मयिखाण सर्वलोकम् हरि ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपातः स भूमिकुं शरदश्रुत्वात् तिस्राङ्गुलं पुरुष एवेदकुं सर्वं यच्च भाव्यं उतामृतशेषानो जदन्येन एतावानस्य महिमातो ज्यायांश्च पुरुषः पादोस्य विश्वभूतानि त्रिपादशां त्रिपादोर्धौदित्पुरुषः पादोस्येहा भवत् पुनः ततो विखं विक्राम शासनानशने अभिजायत विराजो अधिपुरुषः स जातोऽतिमतो पुरा तस्माद्यज्ञा सर्वभूतः संवृतं मृगदाज्यं पशुस्तां चक्रे वायव्यानारण्याग्राम तस्माद्यज्ञा सर्वभूतरिचः सामान् छन्दा तस्माद् जायत तस्माद् स्वा जायन्त ये केचो भयादत्ता गावो जन्रे तस्मात् जाता जावया तं यज्ञं वरिक प्रोक्षन् येन देवाय जन्त साध्यानि यत्पुरुषं व्यदधु कतिधा विकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः उरुतसद्वेष शूद्रो अजायत चन्द्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोत्राद्वाश्च प्राणसमुखादग्नि नाभ्यासीदन्तरिक्षगुंशिष्टोर्द्यौः समवर्तत पद्भ्यां भूमिदिशः श्रोत्रात् तथा लोकामकल्प यत्पुरुषेण अभिखा देवा यज्ञमतन्वतः वसन्तो स्यासीदाज्यं गृह्मैद्मशरदभिः श्रुताश्वासन् परिधः श्रीशतसमित् देवा च धन्वन्तन्वानामवदनन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवा
देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमा सतन्त्र पूर्वे साध्व्याः सन्त्रिदे अद्भ्यः संवृतः पृथिव्यैरसात्स विश्वकर्मणः समवतताग्रे तशतष्टा विदद्रु तन्मर्तस्य देवतमा जानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसा परस्तात् तमेव विदित्वात् पृथ्वेति नान्यपन्था विद्यते प्रजापतिशर्ति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् जो देवेभ्यात्पति जो देवानां पुरोहिता पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवाग्रे यस्तैवं ब्राह्मणो विद्यात् स देवा सन्वसे स्त्रीश्च ते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्रान् व्याप्तं इष्टन्निखाण सर्वलोकम् हरि ओम सहस्रशीरेखा पुरुषा सहस्राक्षः सहस्रपातः स भूमिगुं सर्वश्रुत्वात्तिस्रां पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतावृतशेषानो जदन्येन एतावान् स महिमातो यायांश्च पुरुषा पादोश्च विश्वाभूतान् त्रिपादश त्रिपादोर्धोदैत्पुरुषा पादोस्येहा भवत् पुनः ततोऽपि खङ्व्यक्राम शासनानशने अभि ततो विराट जायत विराजो अधिपुरुषा स जातो भूमिमथो पुरा तस्माद्यज्ञा सर्वहुतः संभृतं बृहदाज्यं पशुस्तां चक्रे वायव्यां नारण्याग्रां सर्वहुतरिचः सामान्य चंदा तस्माद् स्वाजायन्त ये केचो भयादत्त गावो जंग्रे तस्मात् जाता अजावय तं यज्ञं बलिः प्रोक्षन् पुरुषं जातमग्रता तेन देवा ऋषयस्य जेजत्पुरुषं व्यदधु कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किं ऊरुपादा उच्येते ब्राह्मणो स मुखमासीत् बाहु राजन्याकृतः ऋतशल्वेश्च पद्भ्यां शूद्रोजा चंद्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्राद्वाश्च प्राणस मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशेष्टो समवर्तता पद्भ्यां भूमृषा यत्पुरुषेण अभिखा देवा यज्ञमतन्वत वसन्तो शासीदाज्यं गृह्मैद्मशरदभिः सप्ताशासन् परिधय स्त्रीशतसमिधा कृताः देवा अवदन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमान शतन्तत्र पूर्वे साध्व्याः सन्ति अद्भ्यः संवृतः पृथिव्यैरसात्स विश्वकर्मणः समवदताग्रे तशतष्टा विदधुरु तन्मर्तशदेवतमा जानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसा परस्तात् तमेव विदित्वात् पृथ्वी पन्था विद्यते येनाय प्रजापतिशर्ति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् जो देवेभ्यात्पति जो देवानां पुरोहिता पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवाग्रे यस्तैवं ब्राह्मणो विद्यात् स देवा सन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि व्याप्तं इष्टन्निखाण सर्वलोकं वै हरि ओम सहस्रशीरेखा पुरुषा सहस्राक्षः सहस्रपातः स भूमिगुं शरदश्रुत्वात्तिस्रां पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतावृतशेषानो जदन्येन एतावान् स महिमातो ज्यायांश्च पुरुषा पादोश्च विश्वाभूतानि त्रिपादोर्धौदैत्पुरुषा पादोस्येहा भवत् पुनः ततो विखङ्व्यक्राम शासनानशने ततो विराट जायत विराजो अधिपुरुषा स जातो अत्यर्जनिमर्हो तस्माद्यज्ञा सर्वहुता संवृतं बृहदाज्यं पशुस्तां चक्रे वायव्यां नारण्याग्रां तस्माद्यज्ञा सर्वहुतरिचः सामान्ये छन्दा तस्माद् जायत तस्माद् स्वाजायन्त ये केचो भयादत्ता गावो जग्रे तस्मात् जाता तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रता तेन देवा यजन्त साध्यारि यत्पुरुषं व्यदधु कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा ब्राह्मणो स मुखमासीत् बाहु राजन्याकृतः ऋतसद्वेश पद्भ्यां शूद्रो अजाय चंद्रमा मनसो जात चक्षोः सूर्यो अजाय श्रोत्राद्वाश्च प्राणस मुखादग्निर्जायत नाभ्या आसीदन्तरिक्षं शेषोर्द्यौः पद्भ्यां भूमिरिश
श्रोत्रा तथा लोकाम कल्पयन् जत्पुरुषेण अभिखा देवा यज्ञमतन्वत बसन्तोष्यासीदाज्यं ग्रीष्मैर्वशरद्भिः शतसमिदा कृताः देवा च धन्वानाम् अवदन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेह नाकम् सतन्त यत्र पूर्वे साध्व्यः सन्त्रिदे अद्भ्यः संवृतः पृथिवेरसाश्च विश्वकर्मणः समवर्तताग्रे तशतष्टा विदधुर् तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसा परस्तात् तमे विदित्तात् प्रथमे दिनान्य पन्था विद्यते प्रजापतिशर्ति गर्भे अन्तर्जायमानो बहुधा तस्य योनिं परिपश्यन्ति धीरा तस्मिन्नस्तथ्रोनानि विश्वा जो देवेभ्यः तपति जो देवानां पुरोहिता पूर्वो जो देवेभ्यो जातो नमो रुचाय रुचं ब्राह्मण जनयन्तो देवाग्रे यस्तैवं ब्राह्मणो विद्यात् स देवासन्मसे स्त्रीश्च ते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्याप्तं इष्टन्निखाण मुम्बै सरलो हरि ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपातः भूमिगुं शरदश्रुतात् पुरुष एवेदगुं सर्वं यद्भूतं च भाव्यं उत्तम शेषानो जदन्येनात् एतावान् स महिमातो जायांश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादशामृतं दिवे त्रिपादौर्धौदत् पुरुषः पादोस्येह ततो विखंगक्राम शासनान सने अभी ततो विराट जायत विराजो अधिपुरुषा सजातो अत्यर्चप्रसाद भूमिमतो तस्मात् दिग्गात् सर्वभूतः पृखदाज्यम पशुस्तां चक्रे वायव्यं नारण्या ग्राम्यां सजे तस्मात् दिग्गात् सर्वभूतरिचा सामान छंदा तस्माद् जायत तस्माद् स्वा जायन्त जे केचो भयादत्त गावो जगृहे तस्मात् जाता तं यज्ञं वरीक प्रोक्षन् पुरुषं जातमग्रत तेन देवाय जन्त साध्यारिकशजे यत्पुरुषं व्यदधु कतिधा विकल्पयन् मुखं किमस्सात् मूरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यकृतः ऋतुसर्वेश पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जात चक्षुः सूर्यो श्रोत्राद्वाश्च प्राणसम्मुखादग्निरजायत नाभ्यासीदन्तरिक्षं श्रेष्ठोर्दौः समवर्तता पद्भ्यां भूमदिशा श्रोत्रा तथा लोकां यत्पुरुषेण अभिखा देवा यज्ञमतन्वत वसन्तोष्यासीदाज्यं गृह्मैर्वशरद्भिः श्रुताशासन् परिदः श्रीशतसमिदा देवा च धन्वानाम् अवदनन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेह नाकम् सन्त्रिदेवाः अद्भ्यः संवृतः पृथिवीरसास्य विश्वकर्मणः समवर्तताग्रे तशतष्टाविद तन्मर्तस्य देवतमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसा परस्तात् तमे विदित्तात् पृथिवेदिनान्यपन्था विद्यते प्रजापतिशर्ति गर्भे अन्तर्जायमानो बहुधा तस्य योनिं परिपश्यन्ति धीरा तस्मिन्नस्तथोनानि विश्वा जो देवेभ्यः तपति जो देवानां पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवा यस्तैवं ब्राह्मणो विद्यात् स देवासन्मसे स्त्रीश्च ते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि व्याप्तं इष्टन्निखाण वैखाण सर्वलोकं हरि ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं यदन्येनातिरोहति एतावांश्च महिमातो जायांश्च पुरुषा पादोस्य विश्वाभूतानि त्रिपादशामृतं दिवे त्रिपादौर्धौदति पुरुषा पादोस्येहा भवत् पुनः ततो विखंगक्राम शासनान् ततो विराट जायत विराजो अधिपुरुषा स जातो अतिप्रसाद भूमिमतो पुरा तस्मात् दिग्गात् सर्वभूतः संवृतं प्रगदाज्यं वसुस्तां चक्रे ग्राम्यां सजे तस्मात् दिग्गात् सर्वभूतरिचा सामान् छन्दा तस्मादजु तस्मात् जायत तस्मात् स्वा जायन्त ये केचो भयादत्त गावो तस्मात् जाता जावय तं यज्ञं वरीक प्रोक्षन् पुरुषं जातमग्रत तेन देवाय जन् गृहस्य जे यत्पुरुषं व्यदधु कतिधा विकल्पयन् मुखं किमस्यासित् किं बाहु किं ऊरुपात्
ब्राह्मणो स मुखमासीत् बाहुराजन्य कृतः उरुत सर्वे सपद्भ्यां शूद्रो अजायत चंद्रमा मनसो जात चक्षुः सूर्यो श्रोत्राद्वायुः प्राणसमुखादग्निर्जायत नाभ्यासीदन्तरिक्षं शेषोर्ध्योः समर्पद्भ्यां भूमिरिषा श्रोत्रा तथा लोकाम कल्पयन् जत्पुरुषेण अभिखादे वायज्ञमतन्वतः वसन्तो शासीदाज्यं सप्ताश्वासन परिधस्त्री शतसमिधा कृताः देवाज धनन्वानां वदनं पुरुषं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेनाकं महिमानः स्वतन्त्र पूर्वे साध्याः अद्यः संवृतः पृथिवीरसाच विश्वकर्मणः समोतदाग्रे तसदशा तन्मर्तस्य देवतमाजानमग्रे भेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः पुरस्तात् तमेव दित्वातुर्दवेति नान्यपन्था विद्यते प्रजापतिशर्दिगर्भे अन्तर्जायमानो बहुधा विजा तस्य योनिं परिपश्यन्ति धीरा तस्मिन्नस्तद्रोणानि विश्वा जो देवेभ्यः तपतिजो देवानां पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवाग्रे यस्तैवं ब्राह्मणो विद्यात् स देवासन्वसे स्त्रीश्च ते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्रानुरूप व्याप्तमरिष्टन्निखाणमयिखाण सर्वलोकं हरि ओम सहस्रशीरेखा पुरुषः सहस्राक्षः एवेदगुं सर्वं यद्भूतं च भाव्यमूतावतशेषानो जदन्येनातिरो एतावान् स महिमा तो जायां स पुरुषः पादोस्य विश्वाभूतानि पादोस्येहा भवत् पुनः ततोऽपि खङ्व्यक्राम शासनान् सनेऽभि ततो विराट जायत विराजो अधिपुरुषः स जातो अत्यर्मिमतो पुरा तस्माद्दिग्या सर्वभूतः संवृतं बृहदाज्यं वसुस्तां चक्रे वायव्यं नारण्य ग्राम्य तस्माद्दिक्या सर्वभूतरिचः सामान्य छन्दा तस्माद् जायत तस्माद् स्वा जायन्त जे केचो भयादत्ता गावो जङ्ग्रे तस्मात् जाता तं यज्ञं वरिगे प्रोक्षन् पुरुषं जातमग्रत तेन देवाय जन्त साध्यारिखय सजे यत्पुरुषं वेददु कदिदाभ्य मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्यते ब्राह्मणो स मुखमासीत् बाहुराजन्यः कृतः रुद्रसद्वेश पद्भ्यां चंद्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणसमुखादग्निरजायत नाभ्यासीदन्तरिक्षं शेषोर्ध्योः पद्भ्यां भूमिरिषा श्रोत्रा तथा लोकामकल्पयन् यत्पुरुषेण अभिखादे वायज्ञमतन्वतः वसन्तो शासीदाज्यं ग्रीष्मयद्मशरद सप्ताश्वासन परिधः स्त्रीशतसमिधा कृताः देवाज धनन्वानां वदनं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सतन्त्र पूर्वे साध्याः सन्ति अद्यः संवृतः पृथिवेरसात् विश्वकर्मणः संवर्धताग्रे तस्रष्टा वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव दित्वात् प्रथमेति नान्यपन्था विद्यते यनाय प्रजापतिशर्दिगर्भे अन्तर्जायमानो बहुधा तस्य योनिं परिपश्यन्ति धीरा तस्मिन्नस्तद्रोणान् जो देवेभ्यः तपतिजो देवानां पुरोहिता पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवाग्रे यस्तैवं ब्राह्मणो विद्यात् स देवासन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि व्याप्तम् अष्टन्निखाणमयिखाण सर्वलोकं हरि ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सर्वतशपातशताङ्गुलं पुरुष यच वाभ्यम उतावृतशेषानो जदन्येनातिरोहति एतावान् स महिमा तो जायांश पुरुषा पादोस्य विश्वाभूतानि त्रिपादोर्धौदैत्पुरुषा पादोस्येहा भवत् पुनः ततोऽपि खङ्व्यक्राम शासनान् सनेऽभि ततो विराट जायत सजातोऽत्यर्च्य तपसात् भूमिमतो पुरा तस्माद्दिग्या सर्वभूतः संवृतं बृहदाज्यं वसुस्तां चक्रे वायव्यं नारण्याग्राम्या तस्माद्दिग्या सर्वभूतरिचः सामान्य छन्दा तस्माद् जायत तस्माद् स्वा जायन्त जे केचो भयादत्ता गावो जङ्ग्रे तस्मात् जाता तं यज्ञं वरिगे प्रोक्षन् पुरुषं जातमग्रत तेन देवाय जन्त साध्या यत्पुरुषं व्यदधु कदिधाव्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्यते ब्राह्मणो स मुखमासीत् बाहुरा
चंद्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्याः आसीदन्तरिक्ष शिष्टोर्देवः समवर्तता पद्भ्यां भूमिदिशा श्रोत्रात् तथा लोकां यत्पुरुषेण अभिखादेवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीष्मैद्मस्तरदभिः सुताश्वासन् परिदय श्री कृताः देवाज धनन्तन्वानाम् अवदन् पुरुषं पशुं मा यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि व्रतमान्यासन्न तेहनाकं सतन्त्र पूर्वे साध्याः सन्ति देवाः अद्यः संवृतः प्रतिवेरसात् विश्वकर्मणः संवदताग्रे तन्मतस्य देवत्वमा जानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसा परस्तात् तमेव मेदित्वात्प्रतिज्ञान्यपन्था विद्यते प्रजापतिशर्ति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा जो देवेभ्यातपति जो देवानां पुरोहिता पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवाग्रे यस्तैवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्चते लक्ष्मी बहुरात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्याप्तं इष्टन्निखाणमैखाण सर्वलोकं हरि ओम शुद्धबालः सर्वशुद्धबालो मणिबालसाश्विनः श्वेतः श्वेताक्षो पशुपतये कर्णायामावलिप्ता रुद्र पार्जन्याः ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि श्रीकृष्ण परमात्मने नमः सुगन्धितैलानुलेपनं समर्पयामि तत्वस्त्रं ओं युवा सुभाषा परिवेद सौ श्रेयान् भवति जाय श्रीकृष्ण परमात्मने नमः वस्त्रं वस्त्रान्ते आचमनीयं जलं समर्पयामि ओं सुजातो ज्योतिषा शर्म स्वग्ने विश्वरूपगुं संभयस्य विभा श्रीकृष्ण परमात्मने नमः वस्त्रं वस्त्रान्ते आचमनीयं जलं समर्पयामि तथा यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत्सहजम् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बल श्रीकृष्ण परमात्मने नमः यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि ओं गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तां यो श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठचन्दनम् ओम अक्षन्नमीमदन्तयव प्रियः धूषतस्तोषतसभान् नविष्टयामति योजानन्द्रतेः अक्षतां सुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाण ओम ब्रीहयश्च मे यवाश्च मे मासाश्च मे तिलाश्च खल्वाश्च मे प्रियंगवश्च मे नभश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मसूराश्च मे यज्ञेन अहिरिव भोगैः परेति बाहुञ्जाया हेतिं परिवाद हस्तग्नो विश्वाभयुनानि विद्वान् पुमान् पुवांशं परिपा श्रीकृष्ण परमात्मने नानापरिमलद्रव्यान्ते पुष्पाणि पुरुखं वेददूकतिधाव्यकल्पयन्न मुखं किमस्यासित् किं बाहु किमूरुपादा माल्यादीनि सुगन्धीनि हिमालित्यादीनि मया नीतानि पुष्पाणि पूजार्थं श्रीकृष्ण परमात्मने नमः पुष्पाणि पुष्पमालान्ते तुलसीदलम् ओम इदं विष्णुर्विचक्रमे त्रेधा समूढमस्पां सुरेश्वाहा श्रीकृष्ण परमात्मने नमः तुलसीदलं समर्प तुलसीदलान्ते धूपम् ओम धूरसी धुर्वधुर्वन्तं धुर्वतं योऽस्मान् धुर्वति तं धुर्वयं वयं धुर्वामः देवानागुं
षष्ठीतमं प्रपितमं ज्येष्ठतमं देवौतमं वनस्पतिरसोद्भूतो गन्धाढ्यो गन्धोत्तम आग्रे सर्वदेवानां धूपोऽयं धूपम् आग्रापयं प्रत्यक्षदीपं चन्द्रमा मनसो जातचक्षोः सूर्यो अजात् श्रोत्राद्वाश्च प्राणसमुखादग्नि प्रत्यक्षदीपं दर्शयामि हस्तौ प्रक्षाल्य नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु आचमनीयम् ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम पंच प्राणेभ्यः स्वाहा ओम नाभ्या आसीदन्तरिक्षगुंशिष्टोर्द्यौः समवर्तता पद्भ्यां भूमृदिशा श्रोत्रा तथा लोकां देन मुद्रया मृतिकृत्य ग्रासमुद्रया संतर्प्य तालित्रयं पुनराचमनीयं त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव नाथोर्मुक्ष्य मध्ये मध्ये पाणिम् उत्तरापोषणवक्षप्रक्षालनं मुखप्रक्षालनं पादप्रक्षालनं जनसो करोद्वर्तनार्थे चन्दनम् अगुं सुनाते अगुं पृच्छतां परुखा परुगन्धस्ते सुमदायरसु करोद्वर्तनार्थे चन्दनं समर्पयामि श्रीकृष्ण ऋतुबलं याः फलिनिर्या अफला पुष्पायाश्च बृहस्पति प्रसूतास्तान्नो मुञ्चन्तगुं श्रीकृष्णपरमात्मनेन इदं फलं मया देव स्थापितं पुरतः तेन मे सफलाभावतिर्भवेज्जन्मनि ऋतुफलान् समर्पयामि श्रीकृष्णपरमात्मने ऋतुफलान् ते हिरण्य ताम्बूलं यत्पुरुषेण अभिखादेवा यज्ञमतन्वतवसन्तोष्यासीद गृह्मयित्वा श्रीकृष्णपरमात्मने नमः ताम्बूलं समर्पयामि ताम्बूलान्ते हिरण्यद्रव्यदक्षिणा हिरण्यगर्भसमवर्तताग्रे भूतस्य जातः पतिरेकासीत् सदाधार पृथिवीन्द्यामुते मां कस्मै देवाय हिरण्यद्रव्यदक्षिणां समर्पयामि श्रीकृष्णपरमात्मने नमः हिरण्यद्रव्यदक्षिणां आरार्तिक्यम् ओम इदगुं हविः प्रजननं मे असुरसवीरगुं सर्वगणगुं स्वस्तये आत्मसनि प्रजासनि पशुसनि अग्निः प्रजां बहुलां मे करोत्तन्नं पयोरेतो अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिज्योति सूर्य स्वाहा अग्निर्वचो ज्योतिर्वचः स्वाहा सूर्यो वर्चो ज्योतिर्वचः ज्योति सूर्यः सूर्यो ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी असितगिरिशमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पत्रं लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं नय त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिः यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं पशुभ्यः सुशान्तिर् मंत्रपुष्पाञ्जलिं हरि ओम यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न स्वतन्त्रत्र पूर्वे साध्याः सन्ध्रिदेवाः ओम राजाधिराजाय प्रसह्य शाहिने नमो वयं वै श्रवणाय कूर्मये श्रमे कामान् कामकामाय कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय ओम विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्मात् संबाहुभ्यां तमदिशं पदत्रैर्द्या वा भूमि नाना सुगंध पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाण सेवन्तिका बकुल चंपक पाटलाब्जैर्पुन्नागजातिकरवीरलसाल पुष्पै बिल्वप्रवाल तुलसी दलमञ्जरी वे त्वां पूजयामि जगदीश्वर मे कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे
सर्वांगे हरिचंदनम सुललितम कंठे च मुक्तावली गोपस्त्री परिवेशितो गोपाल वंशी विभूषित करान्नवनीरदावात् पीताम्बरादरुणबिम्बफलाधरोष्टात् पूर्णेन्दु सुंदर मुखादरविंद नेत्रात् कृष्णात् परम किमवितत्तमहम् कृष्णात् परम किमवितत्तमहम्। ओम श्री कृष्ण परमात्मने नमः। मंत्रोष्पांजलिं समर्पयामि। अनया पूजया श्री कृष्ण परमात्मा देवता मनः कृतस्य श्रीकृष्ण गोवर्धन सांगता सिद्ध्यर्थम तत्संपूर्ण फल प्राप्त्यर्थम परमांग देवता श्रीकृष्ण प्रसादाच्च परिपूर्णता अस्तु अस्तु परिपूर्ण। गोवर्धनधारी की